मङ्गलश्लोकेन आरम्भं करोमि। प्रशान्ताशेषविघ्नाय दर्पसर्पापसर्पणात् सत्यामृतनिधानाय स्वप्रकाशविकासिने संसारव्यतिरेकाय हृतोत्सेकाय चेतसः प्रशमामृतसेकाय विवेकाय नमो नमः। अन्ते अस्माभिः कः श्लोकः पठितः गतकक्ष्यायां? 50तमः श्लोकः वा अथवा ततः पूर्वं वा? न 500 55 500 एव। 55 जातं वा? न 55 अस्तु 48 अभवत्। इत्युक्ते शिशोरङ्कुशशून्यस्य पातितस्यापथे विटैः क्षणक्षयोपयोगेन स्वप्नेनेव धनेन किं तावत् जातं खलु? तत् पठनीयं वा? अस्तु। इदानीं सर्वेषु श्लोकेषु एतादृशेन धनेन किं प्रयोजनम् इत्युच्यते। तत्र एकैकत्रापि तादृशं किञ्चिदुच्यते यत्र यस्मिन् सन्दर्भे धनेन वयं किमपि कर्तुं न शक्नुमः तादृशाः सन्दर्भाः अत्र उच्यन्ते। तस्मिन् सन्दर्भे धनेन वयं किमपि प्रयोजनं न प्राप्नुमः, धनम् अस्माकं किमपि साहाय्यं न करोति इति उच्यते। तत्र सर्वेषु श्लोकेषु एतादृशेन धनेन किम् इत्युक्ते किं प्रयोजनम् उच्यते। इदानीं शिशोः अंकुशशून्यस्य पातितस्य अपथे विटैः क्षणक्षयोपयोगेन स्वप्नेनेव धनेन किम्। तत्र एकैकस्मिन्नपि श्लोके धनस्य एकैकेन सह तुलना क्रियते। यथा पूर्वस्मिन् श्लोके बन्धेन इव धनेन किं, धनं बन्धः इति। पूर्वस्मिन् श्लोके भारेणेव धनेन किम् इत्युक्तमासीत्, इत्युक्ते धनं भारः इति। ततोपि पूर्वस्मिन् श्लोके पाकगन्धेन इव धनेन किम् इत्युक्ते कीदृशः पाकः इत्युक्ते लशुनस्य असिते पाकगन्धेन तादृशेन धनेन किम्। ततः पूर्वं नष्टबुद्धेः धनेन किम्, कष्टार्हस्य धनेन किम् इत्येवं तत्र एकैकस्मिन्नपि श्लोके धनस्य तुलना एकैकेन पदार्थेन सह क्रियते। अत्र इदानीं स्वप्नेन सह धनस्य तुलना क्रियते, धनं स्वप्नः इव इति। इत्युक्ते स्थिररूपेण न भवति इति तात्पर्यम्। शिशोः अंकुशशून्यस्य पातितस्यापथे विटैः क्षणक्षयोपयोगेन स्वप्नेनेव धनेन किम्। कश्चिदस्ति तस्य शिशुः इत्युक्ते तत्र बालः स्वतन्त्रतया इतस्ततः सञ्चरति, तादृशः कश्चित् बालः अंकुशशून्यः। सः अंकुशशून्यः इत्युक्ते नियन्त्रणेन विना प्रवृद्धः। अंकुशशब्दस्य अर्थः तु तत्र गजस्य नियन्त्रणार्थं यदुपयुज्यते उपकरणं तदेव अंकुशम् इति वस्तुतः। अंकुशशून्यस्य शिशोः इत्युक्ते अत्र तु अंकुशशून्यः इत्युक्ते नियन्त्रणरहितः इति। नियन्त्रणरहितस्य शिशोः पुनः सः शिशुः विटैः अपथे पातितः। विटाः इत्युक्ते वस्तुतः जाराः, असमीचीनमार्गे ये जनान् नयन्ति तादृशाः। विटपुरुषः इत्यस्य वास्तविकः अर्थः कः इत्युक्ते तत्र वेश्याः यत् कार्यं कुर्वन्ति तेषां निर्वहणं करोति अथवा तेषां पालनं करोति, अथवा तेषां कृते न तासां कृते गणिकानां कृते वेश्यानां कृते जनान् प्रेषयन्ति। तादृशं कार्यं ये कुर्वन्ति ते विटाः इति उच्यन्ते वस्तुतः।
ते तत्र वेश्यानां पुनः तत्र वेश्यानां समीपं ये गच्छन्ति तेषां मध्ये मीडियेटर् रूपेण कार्यं कुर्वन्ति तादृशाः विटाः। तादृशैः विटैः अपथे पातितः कश्चित्। अपथः इत्युक्ते अपथः इति न, तत्र वस्तुतः अपथम् इति नपुंसकलिङ्गशब्दः, इत्युक्ते असमीचीनः मार्गः इत्यर्थः। अप्रशस्तः पन्थाः इत्यर्थे अपथम् इति। इति नपुंसकलिङ्गे भवति। एवञ्च अप्रशस्ते पथि पृथक् पृथक् वक्तव्यं चेत् तत्र पथिन शब्दस्य सप्तम्यां पथि इति वक्तव्यम्। अपथम् इति शब्दः यद्यपि अकारान्तः, पथिम् इति शब्दः नकारान्तः भवति। स्वतन्त्रतया यदा पथिन शब्दः प्रयुज्यते तदा नकारान्तत्वेन प्रयोक्तव्यम्। तदानीं तस्य सप्तम्याम् एकवचने पथि इति भवति, प्रथमविभक्तौ पन्थाः इति। अतः अप्रशस्तः पन्थाः अथवा अप्रशस्ते पथि इति वयं पृथक् वदामः चेत्। समासं कुर्मः चेत् अपथे। एवञ्च अपथे पातितः कश्चित् शिशुः कैः विटैः। क्षणक्षयोपयोगेन। स्वप्नेनेव धनेन किम्। तादृशः कश्चित् बालः, बालः इत्युक्ते इदानीं युवकः इति चिन्तयामः। इत्युक्ते सः यदा बालः आसीत् तदानीं नियन्त्रणेन विना प्रवृद्धः इति कारणेन तत्र अनायासेन विटैः अपथे पातितः, असमीचीने मार्गे सः पातितः। तादृशः धनस्य उपयोगं कथं करोति इति तु ज्ञायते, वयं जानीमः। इत्युक्ते कियदपि धनं भवतु तत् क्षणेन नष्टं भवति। कथमिव इत्युक्ते स्वप्नः इव। यथा स्वप्नः क्षणेन नष्टः भवति तद्वत् अत्यल्पकाले एतद् धनमपि नष्टं भवति। अतः तादृशः कश्चित् पुत्रः यस्य भवति तस्य धनम् अस्ति चेदपि किमपि प्रयोजनं नास्ति तेन इति अत्र तात्पर्यम्। अतः क्षणक्षयोपयोगेन इत्युक्ते उपयोगेन क्षणे एव क्षयः भवति। यस्य धनस्य क्षयः क्षणेन एव भवति। केन उपयोगेन। उपयोगः इत्युक्ते तत्र एतादृशकार्यार्थं यः उपयोगः क्रियते तादृशेन उपयोगेन क्षणे यस्य धनस्य क्षयः भवति तादृशेन धनेन, स्वप्नसदृशेन तादृशेन धनेन किं प्रयोजनम् इति। शिशोरङ्कुशशून्यस्य पातितस्यापथे विटैः क्षणक्षयोपयोगेन स्वप्नेनेव भार्यया स्वैरचारिण्या ग्रामस्थस्य नियोगिनः प्रसभं भुज्यमानेन पापाप्तेन धनेन किम्। इदानीं पुत्रः एतादृशः चेत् तत्र धनं नष्टं भवति इत्येकं। द्वितीयं भार्यया स्वैरचारिण्या, यदि तस्य भार्या स्वैरचारिणी इत्युक्ते इदानीं पुत्रस्य यादृशी स्थितिः तादृशी स्थितिः यदि पत्न्याः भवति, भार्यायाः भवति, सा यदि स्वैरचारिणी भवति, ग्रामस्थस्य नियोगिनः, स्वैरचारिण्या भार्यया नियोगिनः ग्रामस्थस्य प्रसभं भुज्यमानेन इत्युक्ते अत्र तु इदं तात्पर्यं सा यस्य पुरुषस्य संगं करोति तेन प्रसभं भुज्यमानं यत् धनम् इत्युक्ते सा तु धनं यस्मिन् पुरुषे सा अनुरक्ता अस्ति, सा स्वैरचारिणी, तस्मिन् धनं व्ययीकरोति
तेन तद् धनं भुज्यते भुज्यते इत्युक्ते उपभुज्यते प्रसभम् इत्युक्ते प्रसभम् इति शब्दस्य वस्तुतः बलेन इत्यर्थः किन्तु अत्र तु यथेष्टम् अथवा नियन्त्रणरहिततया इत्यर्थे अस्माभिः स्वीकर्तुं शक्यते तथा भुज्यमानेन पापाप्तेन धनेन तत्र पापाप्तम् इत्युक्ते पापेन प्राप्तम् इत्यर्थः अथवा यत् धनं पापं प्राप्नोति तादृशं धनं तादृशेन धनेन प्रयोजनं किम् स्वैरचारिण्या भार्यया नियोगिनः ग्रामस्थस्य प्रसभं भुज्यमानेन पापाप्तेन धनेन किम् इत्युक्ते तत्र पूर्वस्मिन् श्लोके पुत्रः यदि तादृशः तर्हि धनं नष्टं भवति इदानीं भार्या यदि तादृशी तर्हि धनं नष्टं भवति अनन्तरं शिष्यसम्पादिताशेष भोगवस्त्रादिसम्पदः गुरोः दम्भेन सिद्धस्य सञ्चितेन धनेन किम् अत्र इदानीं कश्चित् गुरुः शिष्यात् धनं प्राप्नोति इत्युक्ते शिष्यात् धनं सम्पादयति शिष्यसम्पादिताशेष भोगवस्त्रादिसम्पदः शिष्यात् ये अशेषभोगवस्त्रादयः सम्पादिताः भोगवस्त्रादिसम्पदः याः सम्पादिताः केन गुरुणा अत्र शिष्यसम्पादिताशेष भोगवस्त्रादिसम्पदः इति एतत् पूर्णं यत् समस्तपदमस्ति तत् गुरोः इत्यस्य विशेषणं तादृशस्य गुरोः इति अतः सम्पदः इति तत्र षष्ठीविभक्तिः इत्युक्ते येन गुरुणा शिष्यद्वारा वस्त्रादिकं सम्पादितं तत्र अशेषभोगवस्त्रादिकम् इत्युक्ते तत्र केवलं वस्त्रम् इति न तत्र भोगवस्तूनि सर्वाण्यपि अन्तर्गतानि अशेषम् इत्युक्ते सर्वमपि सर्वविधम् इति तथा सम्पादितवान् कश्चित् गुरुः अस्ति तेन दम्भेन सिद्धस्य दम्भेन सिद्धः इत्यपि पुनः दम्भेन सिद्धस्य इत्यपि गुरोः विशेषणं दम्भः इति शब्दस्य वस्तुतः तदर्थं संस्कृते अन्यः कश्चन शब्दः न स्मर्यते मया इदानीं तत्र दम्भ इति शब्दस्य अहङ्कारः इत्यपि अर्थः अस्ति पुनः यत् यदस्ति तद् इतोपि अधिकं दर्शयति कश्चित् इत्युक्ते उत्प्रेक्षा इति न उत्प्रेक्षा इति भिन्ना भवति इत्युक्ते स्वस्य विषये वस्तुतः यावत् सामर्थ्यमस्ति अथवा स्वस्य यावत् ज्ञानमस्ति तदपेक्षया इतोपि अधिकं यः दर्शयति तादृशदर्शनस्वभावः दम्भः इति उच्यते तदेकम् अत्र तु दम्भः इति शब्दः किञ्चित् भिन्नार्थे प्रयुक्तः इति भाति तत्र वञ्चना इत्यर्थे प्रयुक्तः इति अत्र भाति वस्तुतः दम्भः इति शब्दस्य अर्थः यद् अल्पमस्ति तत् इतोपि किम् अधिकतया यत् दृश्यते तादृशः स्वभावः दम्भः इति उच्यते किन्तु अत्र तु वञ्चनम् अथवा अन्यायमार्गः इत्येवम् अर्थः स्वीकर्तुं शक्यते तादृशेन मार्गेण यत् धनं सञ्चितं तेन धनेन किं प्रयोजनम् दम्भेन सिद्धस्य गुरोः सञ्चितेन धनेन किम् अतः शिष्यसम्पादिताशेष भोगवस्त्रादिसम्पदः दम्भेन सिद्धस्य गुरोः
यत् धनं सञ्चितमस्ति इत्युक्ते तेन गुरुणा सञ्चितं यत् धनमस्ति तेन किं प्रयोजनम्? अनन्तरं राजकोषनियुक्तस्य चौर्यचिह्नेन केवलं व्ययेन शङ्कनीयस्य वधेनेव धनेन किम्? राजकोषनियुक्तः, राजकोषे नियुक्तः कश्चित् इत्युक्ते तत्र कोषस्य निर्वहणं कर्तुं यः नियुक्तः तस्य उपरि यदा कदापि आरोपः भवितुमर्हति, संशयः भवितुमर्हति, तत्र येन केनापि प्रकारेण व्ययः कृतः चेत् तदा तत्र यः नियुक्तः जनः अस्ति तस्मिन् कार्ये तस्य विषये सन्देहः भवितुमर्हति, शङ्का भवितुमर्हति। इत्युक्ते चोरः इति सः चिह्नितः अपि भवितुमर्हति, इत्युक्ते चौर्यस्य आरोपः तदुपरि भवितुमर्हति। अतः तद् धनं चौर्यचिह्नं, चौर्यचिह्नम् इत्युक्ते चौर्यलक्षणं, चौर्यम् एव चिह्नं यस्य तत् इत्येवं तत्र बहुव्रीहिसमासः कर्तव्यः। इत्युक्ते यस्य धनस्य लक्षणमेव चौर्यं, लक्षणमेव चौर्यम् इत्युक्ते चौर्यस्य आपादनं येन धनेन भवितुमर्हति तादृशं धनम् इति तात्पर्यम् अत्र ग्रहीतव्यम् अस्माभिः। एषा समस्या कस्य भवति? यः राजकोषे नियुक्तः तस्य। इत्युक्ते राजकोषः इत्युक्ते राज्ञः तत्र कोषः इत्युक्ते भाण्डारं यद्भवति तस्य निर्वहणार्थं यः नियुक्तः सः। तेन यः कोऽपि व्ययः क्रियते चेत् तत्र यदा कदापि सन्देहः भवितुमर्हति। अतः तत् धनं केन सदृशम् इत्युक्ते वधेन सदृशम्, इत्युक्ते मरणेन सदृशम्। तादृशेन धनेन किं प्रयोजनम् इत्युक्ते अत्र एकैकस्मिन्नपि श्लोके यत्किञ्चित् नेगेटिव् अंशाः ये केऽपि सन्ति तादृशैः सह धनस्य तुलना क्रियते। एकैकस्मिन्नपि श्लोके तादृशेन एकैकेन अंशेन सह धनस्य तुलना क्रियते, तादृशं सन्दर्भं स्वीकृत्य। अत्र इदानीम् एतस्मिन् श्लोके वधेन सह तस्य तुलना क्रियते। किमर्थम् इत्युक्ते तत्र मरणसदृशं तत्, इत्युक्ते मरणेन या हानिः प्राप्यते सा एव हानिः धनेनापि प्राप्येत। केन? तत्र नियुक्तेन पुरुषेण, तस्मिन् कार्ये नियुक्तेन पुरुषेण। अतः तेन धनेन किं प्रयोजनम्? राजकोषनियुक्तस्य चौर्यचिह्नेन केवलं व्ययेन शङ्कनीयस्य वधेनेव धनेन किम्? अनन्तरम् अज्ञातभाविचौरादिदोषैर्नित्यविनाशिना हास्यैकहेतुना लोके गणकस्य धनेन किम्? अज्ञातभाविचौरादिदोषैर्नित्यविनाशिना हास्यैकहेतुना लोके गणकस्य धनेन किम्? गणकः, गणकः इत्यस्य यः गणनां करोति सः गणकः। इत्युक्ते इदानीम् आधुनिकभाषायाम् अकौण्टेण्ट् इत्यादि इत्येवं वक्तुं शक्यते। इत्युक्ते तादृशं कार्यं यः करोति सः गणकः। इत्युक्ते यः गणयति सः गणकः इति तत्र सरलः अर्थः स एव। अकौण्टेण्ट् इति वयम् अत्र अर्थं स्वीकर्तुं शक्नुमः। तस्य धनम् इत्युक्ते तेन यस्य धनस्य निर्वहणं तेन करणीयं तस्य कीदृशी स्थितिः भवति इति चेत् तत् धनं हास्यैकहेतुः भवितुमर्हति। किमर्थम् इत्युक्ते अज्ञातभाविचौरादिदोषैः नित्यविनाशिना। इत्युक्ते अग्रे चौर्यं भवितुमर्हति, अज्ञातं यत् भाविचौर्यम्। इत्युक्ते तत्र चौर्यं जातम् इति न, किन्तु तत्र गणनायां यः कोऽपि दोषः भवितुमर्हति।
तेन तत्रापि पुनः चौर्यस्य आपादनं भवितुमर्हति। चौर्यं कदाचित् अन्येनापि क्रियेत। एतैः दोषैः नित्यं विनाशी भवति तद्धनम्। इत्युक्ते तस्य धनस्य नाशः यदा कदापि भवितुमर्हति, यस्मिन् कस्मिन्नपि वा क्षणे भवितुमर्हति। अतः नित्यविनाशी इति। नित्यविनाशी इत्युक्ते सर्वदा विनष्टं भवति इति न, किन्तु यदा कदापि विनष्टं भवितुमर्हति इति। तादृशं धनं हास्यैकहेतुः भवति, इत्युक्ते हास्यस्य कारणं भवति। केवलं हास्यस्य कारणं भवति। हास्यैकहेतुः इत्युक्ते केवलं हास्यस्य कारणीभूतं भवति। तेन धनेन किं प्रयोजनम् इत्युक्ते गणकस्य धनं तादृशं भवति। इत्युक्ते गणकेन निर्वहणीयं यत् धनमस्ति तत् धनं तादृशं भवति। तेन किं प्रयोजनम्? अज्ञातभाविचौरादिदोषैर्नित्यविनाशिना हास्यैकहेतुना लोके गणकस्य धनेन किम्? पिटकस्येव पूर्णस्य पीडनीयस्य भूभुजा निष्पाकशाकभोज्यस्य ग्रामीणस्य धनेन किम्? अग्रे ग्रामीणस्य धनं। ग्रामीणः इत्युक्ते तत्र ग्रामे कश्चित् कृषिकार्यं करोति, तेन धनं सम्पादितं। धनमित्युक्ते अत्र सामान्यतः तत्र ये कृषिकाः भवन्ति अथवा ये वणिजः भवन्ति अथवा ये तत्र आहत्य वाणिज्यं वा अथवा कृषिकार्यं वा यत्किमपि, प्राचीनकाले तत्र एवमासीत् यत् ते उत्पादयन्ति तत्र षष्ठः भागः कररूपेण दातव्यः इति। करः इत्युक्ते टैक्स्। षष्ठः भागः 1/6 यः भागः भवति तादृशः सः भागः कररूपेण राज्ञे दातव्यः इति। इत्युक्ते राज्ञा यदा कदापि ते पीडिताः भवन्ति, इत्युक्ते करसङ्ग्रहव्याजेन राज्ञा ते सर्वदापि पीडिताः भवन्ति। तैः धनम् अर्जितं, किन्तु तस्य धनस्य स्थितिः कीदृशी भवति इत्युक्ते तत्र एकं दृष्टान्तं दर्शितवान्। पूर्णस्य पिटकस्य इव। पिटकः इत्युक्ते पिम्पल्स्, तत्र चर्मणि भवति खलु। यदा तत् वर्धते तत् पूर्णं भवति तदानीं किं भवति, तस्य स्फोटः भवति। इत्युक्ते यदा कदापि तस्य स्फोटः भवितुमर्हति। अतः पूर्णं पिटकं यदा कदापि स्फोटितुम् अर्हति, तद्वत् ग्रामीणेन सम्पादितं धनम्। इत्युक्ते कृषिकार्यद्वारा वाणिज्यद्वारा वा सम्पादितं धनं तादृशम्। इत्युक्ते यदा कदापि तत् कररूपेण राज्ञा स्वीक्रियेत, तेन धनेन किं प्रयोजनम्? भूभुजा पीडनीयस्य। पीडनीयम् इत्युक्ते तत्र पीडनीयम् इति शब्दस्य पीड्यमानम् इत्यर्थः। यद्यपि अन्यर् प्रत्ययः अस्ति तथापि तत्र इत्युक्ते अवश्यं पीडा करणीया इत्यर्थः नास्ति, अपि तु केवलं पीड्यते इत्यर्थः। अतः भूभुजा इत्युक्ते राज्ञा इति। भूभुज् इति तत्र जकारान्तं प्रातिपदिकं। तत्र प्रथमविभक्तौ भूभुक् इति ककारः भवति, राजा इत्यर्थः। तेन भूभुजा पीडनीयस्य इत्युक्ते पीड्यमानस्य, ग्रामीणस्य, पुनः निष्पाकशाकभोज्यस्य। तत्र निष्पाकशाकभोज्यस्य इत्यस्य तत्र पाठान्तरमपि दत्तं, विशेषशाकभोगस्य इति।
द्वयोर्मध्ये किं युक्ततरम् इति अस्माभिः चिन्तनीयम्। इत्युक्ते पाकादिकं कृत्वा यत् तत्र शाकानां भोजनं यत् क्रियते तत् न भवति, इत्युक्ते तादृशं सुखं न भवति। इत्युक्ते तेन उत्पादितम् अपि सः उपभोक्तुं न शक्नोति इति। एतस्य शब्दस्य तात्पर्यं तेन यत् उत्पादितं धान्यं वा यत्किमपि आहारवस्तु तेन यत्किञ्चित् उत्पादितं तत् सः उपभोक्तुं न शक्नोति। इत्युक्ते पाकादिद्वारा तत् भोज्यं न भवति धनम्। अत्र इदानीं धनम् इति वयं यद् वदामः तत् सर्वम् इदानीं यथा वयं धनम् इति वदामः करेन्सी रूपेण विद्यमानमेव इति न। अत्र धनम् इत्युक्ते धान्यरूपेण विद्यमानं धनम्। यतोहि इदानीम् अस्माभिः सहस्रवर्षेभ्यः पूर्वं यथा आसीत् स्थितिः सा स्थितिः चिन्तनीया। अतः तत्र धनम् इत्युक्ते साक्षात् धान्यरूपं धनम्, अथवा कृषिद्वारा यत् उत्पाद्यते तदुत्पादितं यत्किञ्चित् भवतु तदेव तत्र धनम् इति। तत् धनम् उपभोक्तुं न शक्यते, कररूपेण राज्ञा यदा कदापि स्वीक्रियेत, अतः तेन किमपि प्रयोजनं नास्ति इति। पिटकस्यैव पूर्णस्य पीडनीयस्य भूभुजा निष्पाकशाकभोज्यस्य ग्रामीणस्य धनेन किम्। अनन्तरं गृहिणी विग्रहोग्रस्य मुहुस्तृण उपेक्षया कोपोपवासनिश्वाससन्तप्तस्य धनेन किम्। गृहिणी विग्रहोग्रस्य, गृहिण्या सह इत्युक्ते गृहिणी इत्युक्ते अत्र पत्नी इत्यर्थः। गृहिण्या सह विग्रहं कृत्वा, विग्रहः इत्युक्ते कलहः इत्यर्थः। तेन उग्रः। एकश्लोकः च्युतः इति मन्ये। क्षम्यतां सत्यं, तत्र ततः पूर्वमेकः श्लोकः अस्ति। सत्यं कलमाक्रान्तविश्वस्य मशीकृष्णस्य भोगिनः आसन्नबन्धनस्यान्ते दिविरस्य धनेन किम्। कलमाक्रान्तविश्वस्य, अत्र कलम् इति वस्तुतः एतत् संस्कृतपदं न। कलमः इति उर्दुपदं, तत्र उर्दुभाषायाम् अस्ति खलु। पेन् इत्यस्मिन् अर्थे, लेखनी इत्यर्थे कलम् इति शब्दः अस्ति खलु। सः वस्तुतः उर्दुशब्दः, इत्युक्ते क्षेमेन्द्रस्य काले तस्य उपयोगः आरब्धः आसीत्। क्षेमेन्द्रः तु तत्र काश्मीरे आसीत्। तत्र उर्दुशब्दः इत्युक्ते उर्दुभाषा तु वस्तुतः अनन्तरं जाता, किन्तु ततः पूर्वम् उर्दुभाषायाः अपि यत् मूलमस्ति पर्शियन् भाषा, प्रायः पर्शियन् भाषायाः मूलभूततया पर्शियन् भाषायाः पदं स्यात् तत्। ततः ये आक्रमणं कृतवन्तः ते तु आदौ काश्मीरम् अथवा काश्मीरं तथैव पञ्जाब् प्रान्तमेव आक्रान्तवन्तः। अतः तावता तस्मिन् प्रदेशे क्षेमेन्द्रः तु काश्मीरीयः, काश्मीरप्रान्ते आसीत्। अतः तत्र एतस्य शब्दस्य प्रचारः प्रायः अधिकतया जातः इति मन्ये तस्मिन् काले। महोदय, मया श्रुतं यत् पाणिनिव्याकरणे एतानि पदानि पाणिनिव्याकरणं न अनुसरति तादृशपदानि यदि वयं संस्कृते आनयामः तस्य अङ्गीकारं न प्राप्स्यते इति। सो क्षेमेन्द्रस्य काले तादृशनियमः किमपि नासीत् वा? न, तथा वस्तुतः तथा नियमः कोऽपि नासीत्। नासीदिति इत्युक्ते तथा नियमं वयं कुत्रापि न पश्यामः, यतोहि न तत्र अङ्गीकारं न प्राप्तं, तेन कारणेन एव संस्कृतस्य एतद् अन्ते वदामि अहम्, अन्ते वदामि। अस्तु। एवञ्च एतत् वस्तुतः
साक्षात् संस्कृतपदम् इति न, किन्तु तत्र भाषान्तरस्य पदं लेखनी इत्यस्मिन् अर्थे प्रयुक्तं पदं। तेन आक्रान्तविश्वस्य इत्युक्ते एतत् कस्य विषये उच्यते अत्र इत्युक्ते दिविरस्य। दिविरः इत्युक्ते कायस्थः इति तत्र अधः अर्थः दत्तः। कायस्थः इत्युक्ते यः लेखनादिकार्यं करोति सः। इत्युक्ते यत्किमपि डाक्युमेण्ट् यत्किमपि लेखनीयं चेत् ऑफिशियली यत्किमपि लिख्यते तत्सर्वं एते कुर्वन्ति स्म। विशेषरूपेण तत्र राज्ञः ये व्यवहाराः भवन्ति, इत्युक्ते राज्यस्य ये व्यवहाराः भवन्ति तत्सम्बद्धानि यानि पत्राणि लेखनीयानि, तत्सम्बद्धं यत्किमपि लेखनीयं चेत् तत् लेखनकार्यम् एते कुर्वन्ति स्म। यतोहि इदानीं तु लेखनं यः कोऽपि कर्तुं शक्नोति, किन्तु तस्मिन् काले लेखनकार्यं करणीयं चेत् तत्र किञ्चित् कौशलम् अपेक्षितमासीत्। अतः तथा लेखनमेव काचित् वृत्तिः इव तस्मिन् काले आसीत्। तादृशीं वृत्तिं ये कुर्वन्ति ते कायस्थाः इति उच्यन्ते स्म। वस्तुतः स्वामी विवेकानन्दवर्यः सोऽपि वस्तुतः तस्मिन्नेव कुले जातः, तत् कायस्थकुले। इत्युक्ते सः कश्चन वर्गः अथवा सा काचित् जातिः अपि आसीत्। इत्युक्ते तत् कार्यं ये कुर्वन्ति तेषामेव काचित् जातिः इत्यपि अनन्तरं अग्रे आगतम्। सः एव दिविरः इति। दिविरः इति तस्य अपरं नाम, अपरं पर्यायवाचकं पदम्। सः तु लेखन्या विश्वमेव आक्रामति। विश्वमेव आक्रामति इत्युक्ते तत्र लेखनद्वारा सः यत्किमपि कर्तुं शक्नोति इति। तत्र कायस्थानां विषये एव क्षेमेन्द्रस्य अन्यदेकं काव्यमस्ति, केवलं कायस्थानां विषये। इत्युक्ते कायस्थाः कथं कुर्वन्ति इत्युक्ते ते विशेषरूपेण वञ्चनां कथं कुर्वन्ति इति, ते कीदृशम् अकार्यं कुर्वन्ति स्म इत्युक्ते क्षेमेन्द्रस्य काले तद्विषये एव एकं भिन्नम् एकं काव्यं रचितवान्। तत्र तस्य नाम इदानीं तस्य नाम न स्मरामि। अस्तु, अनन्तरं स्मृत्वा अग्रिमकक्षायां वदिष्यामि। एवञ्च एतादृशाः कायस्थाः ते तु लेखनीद्वारा यत्किमपि कार्यं कर्तुं शक्नुवन्ति। अतः कलमाक्रान्तविश्वस्य कायस्थस्य, कलमाक्रान्तविश्वः इति कायस्थः इत्यस्य विशेषणं। कलमाक्रान्तविश्वस्य कायस्थस्य येन कलं द्वारा, इदानीं कलम् इति शब्दात् विभक्तियोजनमपि कष्टाय, यतोहि तत् संस्कृतपदं न इति कारणेन। योजनीयं चेत् कलम् इति मकारान्तशब्दः इति स्वीकृतं चेत् मकारान्तशब्दस्य यथा रूपाणि भवन्ति तदनुसारम् अस्माभिः प्रयोगः करणीयः। यथा तत्र प्रशाम् इति कश्चन शब्दः अस्ति, मकारान्तशब्दः। तत्र मकारस्य उपयोगः शब्दस्य अन्ते अस्माभिः बहुत्र दृश्यते, किन्तु प्रातिपदिकं मकारान्तम् इति अतीव दुर्लभम्। यथा अकारान्तशब्दाः ये सन्ति, गृहशब्दः, वनशब्दः, द्वारशब्दः इत्येवं प्रसिद्धाः अकारान्तशब्दाः ये सन्ति तेषाम् अन्ते मकारः श्रूयते, किन्तु तत्र प्रातिपदिकं मकारान्तं न। प्रथमविभक्तौ एकवचने मकारान्तं भवति, तत् प्रातिपदिकम् अकारान्तं, किन्तु मकारान्तशब्दः इति अत्यन्तं विरलः। तत्र सिद्धान्तकौमुद्याम् उदाहरणं दर्शयितुं प्रशाम् इति एकः शब्दः स्वीकृतः।
प्रशामित्युक्ते यः प्रशाम्यति सः प्रशाम्यति इत्युक्ते यः प्रशान्तः भवति सः प्रशाम् इति। सः प्रशाम् इति न वक्तव्यं, तत्र प्रथमविभक्तौ प्रशान् इति वक्तव्यम्। इत्युक्ते प्रथमाविभक्तौ एकवचने नकारः भवति अन्ते, द्विवचने पुनः प्रशामौ इति तत्र मकारः एव, किन्तु प्रथमाविभक्तौ एकवचने नकारः भवति। प्रशान् प्रशामौ प्रशामः प्रशामं प्रशामौ प्रशामः प्रशामा प्रशान्भ्यां प्रशान्भिः इत्येवं। पुनः तत्र प्रशान्भ्याम् इति नकारः भवति। तथैव एतदपि स्वीकुर्मः चेत् कलम् इति प्रातिपदिकं स्वीकृतं चेत् कलन् इति वक्तव्यम्। अतः एतत् सर्वं किमर्थं वदामि इत्युक्ते इदानीं कलमाक्रान्तः विश्वः कलमाक्रान्तं विश्वं येन सह इति विग्रहवाक्यं वक्तव्यं। कलमाक्रान्तम् इत्यपि पुनः समस्तपदमेव, तस्य विग्रहवाक्यं वक्तव्यं चेत् कलम् इति शब्दस्य तृतीयाविभक्तौ एकवचने प्रयोगः करणीयः। कदाचित् कलमा आक्रान्तं कलमाक्रान्तम् इति वक्तव्यं भवति। अस्तु, कलमाक्रान्तविश्वस्य मशीकृष्णस्य, अत्र मशीकृष्णः इत्युक्ते मशी इत्युक्ते तत्र इङ्क्, मष्याः उपयोगं सः करोति इति कारणेन सः स्वयं कृष्णः सञ्जातः इति एतत् व्यङ्ग्यरूपेण वस्तुतः। मशीकृष्णः इत्युक्ते तस्य स्वभावः कृष्णवर्णीयः सञ्जातः इत्यस्य व्यङ्ग्यरूपेण मशीकृष्णः इति, मशीद्वारा सः कृष्णवर्णीयः सञ्जातः इति। अतः मशीकृष्णस्य भोगिनः, यः भोगं करोति सः भोगी। आसन्नबन्धनस्य इत्युक्ते तेन कीदृशं कार्यं क्रियते इति द्योतयितुम् एतत् पदं प्रयुक्तम्, आसन्नबन्धनः इति। इत्युक्ते तस्य बन्धनं यदा कदापि भवितुमर्हति। आसन्नं बन्धनं यस्य सः, आसन्नबन्धनः तस्य, आसन्नबन्धनस्य, अन्ते आसन्नबन्धनस्य इत्युक्ते सः यत् कार्यं करोति तस्य परिणामरूपेण अन्ते किं भवति, तस्य बन्धनं भवितुमर्हति। तादृशस्य दिविरस्य धनेन किम् इत्युक्ते सः वञ्चनया यत्किमपि धनं सम्पादयतु तेन किं प्रयोजनम् इति। कलमाक्रान्तविश्वस्य मशीकृष्णस्य भोगिनः आसन्नबन्धनस्य अन्ते दिविरस्य धनेन किम्। अनन्तरं गृहिणी विग्रहोग्रस्य मुहुस्तृण उपेक्षया कोपोपवासनिश्वाससन्तप्तस्य धनेन किम्। गृहिणी विग्रहोग्रस्य, गृहिण्या सह इत्युक्ते पत्न्या सह विग्रहं कृत्वा इत्युक्ते कलहं कृत्वा यः उग्रः इत्युक्ते कुपितः, तस्य तृण उपेक्षया, तत्र पदं तत्र सम्यक् नास्ति इति तदर्थमेव तत्र प्रश्नार्थकचिह्नं दत्तम्। यतोहि तृण उपेक्षया इति एवं सन्धिः वस्तुतः न भवति। तृणस्य उपेक्षया इति वा अथवा तृणस्य उपेक्षा इत्यर्थे यदि समासः क्रियते तर्हि तृणोपेक्षा इति वक्तव्यम्। एवं रीत्या तत्र अकारान्तशब्दः चेत् भवितुमर्हति, अथवा अकारान्तशब्दः चेदपि भवितुं नार्हति, सकारान्तशब्दः चेत् एवं भवितुमर्हति। तृणशब्दः अकारान्तः इति कारणेन एतादृशं रूपं न भवति। अस्तु, किमपि तत्र तात्पर्यं वयम् एवं स्वीकर्तुं शक्नुमः, यः तृणम् इव उपेक्षितः तादृशस्य, अथवा तृणम् इव यस्य उपेक्षा कृता तस्य कोपोपवासनिश्वाससन्तप्तस्य इत्युक्ते कलहं कृत्वा कोपेन उपवासेन वा निश्वासेन वा, निश्वासः इत्युक्ते तत्र दुःखेन, निश्वासः किमर्थं क्रियते, दुःखकारणेन।
यत्र कुत्रापि निःश्वासः इति शब्दः आगतः चेत् तत्र निःश्वासस्य कारणीभूतं किम् इत्युक्ते दुःखं तथैव निराशता अथवा कोपः अपि भवितुमर्हति। एतैः कारणैः यः निःश्वासः जायते तेन सन्तप्तः, तेन तप्तः, तेन पीडितः कश्चित् भवति, तस्य धनेन किं प्रयोजनम् इत्युक्ते सः शान्त्या तस्य उपयोगं कर्तुं न शक्नोति इति। सः तत्र कलहं कृत्वा तेन आधुनिकभाषायां वक्तव्यं चेत् डिप्रेशन् इत्यादिकं प्राप्य उपवासं करोति, कोपेन निःश्वासं करोति। एवं एतेन पीडितस्य सन्तप्तस्य धनेन किमपि प्रयोजनं नास्ति इति। गृहिणी विग्रहोग्रस्य मुहुस्तृण उपेक्षया कोपोपवास निःश्वास सन्तप्तस्य धनेन किम् मलिनस्य कुवस्त्रस्य स्वल्पाशनपरस्य च दारिद्र्याधिककष्टस्य कदर्यस्य धनेन किम्। कदर्यः इति पूर्वमपि अस्माभिः दृष्टम्। इत्युक्ते इदानीम् एषा पत्नी उपदेशं करोति खलु पत्युः, सः पतिः स्वयं कदर्यः। कदर्यः इत्युक्ते कृपणः। तस्य धनेन किं प्रयोजनं? किमर्थं? सः किं करोति? मलिनस्य, सः सर्वदापि मलिनः एव तिष्ठति। कुवस्त्रस्य, कुत्सितं वस्त्रं धरति। इत्युक्ते समीचीनं वस्त्रम्, उत्तमं वस्त्रं कदापि न धरति। शीर्णं वस्त्रम् अथवा पुरातनं वस्त्रम् अथवा नष्टं वस्त्रं धरति। स्वल्पाशनपरः, स्वल्पम् एव अश्नाति। इत्युक्ते किञ्चिदेव अश्नाति। स्वल्पम् अशनं यस्य, अथवा स्वल्पाशनपरः इत्युक्ते स्वल्पमेव अशनं यः सर्वदा करोति तादृशः इति। तादृशस्य कदरीयस्य दारिद्र्याधिककष्टस्य, तस्य कष्टं कीदृशम् इत्युक्ते दारिद्र्यादपि अधिकम्। तत्र दारिद्र्यम् इत्युक्ते किं? तस्य धनं न भवति, तस्य धनं नास्ति इति कारणेन सः तस्य उपयोगं कर्तुं न शक्नोति। किन्तु एतस्य धनम् अस्ति, धनस्य संग्रहार्थं, धनस्य अर्जनार्थं सः श्रमं कृतवान्, किन्तु तस्य उपयोगं कर्तुं न शक्नोति। इत्युक्ते एतस्य दुःखं दारिद्र्यापेक्षया अधिकम्। अतः दारिद्र्याधिकं कष्टं यस्य सः दारिद्र्याधिककष्टः इति कदर्यस्य इत्यस्य विशेषणं तत्। एवञ्च दारिद्र्याधिककष्टस्य कदर्यस्य धनेन किं प्रयोजनम्। एवञ्च मलिनस्य कुवस्त्रस्य स्वल्पाशनपरस्य च दारिद्र्याधिककष्टस्य कदर्यस्य धनेन किम्। अनन्तरं निर्धनाः सुखिनो दृष्टाः साधनाश्चातिदुःखिताः सुखदुःखोदये जन्तोः दैवाधीने धनेन किम्। एकक्षणम्। अस्तु। निर्धनाः सुखिनः दृष्टाः। अन्ते एवं वदति, ये निर्धनाः सन्ति तेऽपि सुखिनः भवन्ति इत्येतत् अस्माभिः दृष्टम्। इत्युक्ते सुखी भवितुं धनम् अनिवार्यं नास्ति, अतः निर्धनाः अपि सुखिनः दृष्टाः। साधनाश्चातिदुःखिताः, क्षम्यतां, साधनाः न सधनाः, सधनाश्च अतिदुःखिताः। दृष्टाः इति पुनः अध्याहार्यं, दृष्टाः इत्यनेन सह अत्रापि अन्वयः भवति। ये सधनाः इत्युक्ते धनेन सहिताः ये सन्ति तेऽपि अतिदुःखिताः दृष्टाः। इत्युक्ते धनरहिताः सुखिनः अपि दृष्टाः, धनवन्तः दुःखिताः अपि दृष्टाः। इत्युक्ते धनम् अस्ति चेत् सुखं, धनं नास्ति चेत् दुःखम् इत्येतत्
अस्माभिः लोके सर्वत्र न दृष्टम् इति एषः नियमेन कुत्रापि अस्माभिः न दृश्यते। अतः सुखदुःखोदये जन्तोः दैवाधीने धनेन किम्? जन्तोः सुखदुःखोदये दैवाधीने सति, जन्तोः सुखदुःखोदयः सुखस्य वा उत्पत्तिः अथवा दुःखस्य वा उत्पत्तिः दैवाधीना इत्युक्ते स्वयं अस्माकं नियन्त्रणे नास्ति। अस्माकं सुखमपि दैवाधीनं, दुःखमपि दैवाधीनं, धनाधीनं न भवति। अतः सुखं वा दुःखं वा एतद्वयमपि दैवाधीनम् इति कारणेन धनेन किं प्रयोजनम्? निर्धनाः सुखिनो दृष्टाः सधनाश्चाति दुःखिताः सुखदुःखोदये जन्तोः दैवाधीने धनेन किम्? अनन्तरं समानेषु व्यतीतेषु स्वजनेषु न्यचेतसः विरसासारसंसारविरक्तस्य धनेन किम्? समानेषु व्यतीतेषु स्वजने शून्यचेतसः विरसासारसंसारविरक्तस्य धनेन किम्? समानाः ये सन्ति ते व्यतीताः। तत्र समानाः इत्युक्ते तत्र समवयस्काः इति अर्थः अत्र स्वीकर्तुं शक्यः। समवयस्काः इदानीं व्यतीताः। व्यतीताः इत्युक्ते ते नष्टाः। पुनः तत्र स्वजने इति अपि तत्र उक्तम्। इत्युक्ते स्वजनाः ये समानाः इत्युक्ते समवयस्काः ये स्वजनाः इत्युक्ते स्वीयाः जनाः, स्वीयाः बान्धवाः। किन्तु तत्र स्वजने इति एकवचने प्रयोगः कृतः। अतः तत्र फुट्नोट् मध्ये पाठान्तरं दत्तं जनेषु इति। इत्युक्ते स्व इति तत्र नास्ति, केवलं जनेषु इति। तत्र यतोहि स्वजने इति उक्तं चेत् तत्र तत् विशेषणं भवितुं नार्हति, एकवचने अस्ति इति कारणेन। अतः समानेषु व्यतीतेषु जनेषु शून्यचेतसः। किन्तु जनेषु इति उक्तं चेत् छन्दोभङ्गः भवति तत्र। अतः शुद्धः पाठः कदाचित् भिन्नः कश्चन स्यात्। इदानीं प्राप्तः पाठः एषः अस्ति इति अत्र एतद्वयं दर्शितं। किन्तु तात्पर्यं तु वयं ज्ञातुं शक्नुमः अनायासेन। इत्युक्ते स्वीयाः इत्युक्ते मित्राणि वा बान्धवाः वा समवयस्काः ते सर्वेपि व्यतीताः। पुनः विरसासार संसार विरक्तस्य। विरसः इत्युक्ते तत्र जीवने रसस्य अपगमः इत्युक्ते जीवने विरक्तिः तस्य जाता। न, विरसः इति तत्र संसारस्य विशेषणं। विरसः पुनः असारः इति। विगतः रसः यस्मात् सः संसारः इत्युक्ते तस्य कृते, यस्य बान्धवाः व्यतीताः मृताः, तस्य कृते संसारः विरसः भवति, असारश्च भवति। साररहितः, रसरहितः, साररहितश्च। रसः इत्युक्ते तत्र उत्साहः, सन्तोषः, सः तत्र न भवति। पुनः तत्र सारः अपि न भवति। सारः इत्युक्ते किमपि सत्त्वं। संसारे कोऽपि अर्थः न भवति, किमपि मूल्यं न भवति। तेन कारणेन विरक्तः। तादृशस्य कस्यचित् धनेन किं प्रयोजनम्? एवञ्च समानेषु व्यतीतेषु स्वजने शून्यचेतसः विरसासार संसार विरक्तस्य धनेन किम्? अनन्तरं
यथावाप्तोपयुक्तार्थनिश्चिन्तस्य विपश्चितः अत्यल्पपरितुष्टस्य सन्तुष्टस्य धनेन किम्। यथावाप्तोपयुक्तार्थनिश्चिन्तस्य विपश्चितः। इदानीं कश्चित् विपश्चित् अस्ति। विपश्चित् इत्युक्ते विवेकी ज्ञानी इत्यर्थः। तस्य विपश्चितः सः कीदृशः? यथावाप्तोपयुक्तार्थनिश्चिन्तः। तेन अर्थः अवाप्तः उपयुक्तश्च। सः धनं सम्पादितवान्, तस्य उपयोगमपि सम्यक् कृतवान्। यथा अवाप्तं तथा उपयुक्तम् इत्युक्ते यथा तेन धनं सम्पादितं तथैव तेन धनम् उपयुक्तमपि। तथा कृत्वा सः निश्चिन्तः। तादृशः कश्चित् अस्ति विपश्चित् इत्युक्ते ज्ञानी अथवा विवेकी। सः अत्यल्पपरितुष्टः इत्युक्ते अल्पेनैव धनेन परितुष्टः सन्तुष्टः। परितुष्टः इत्युक्ते तृप्तः इति। सन्तुष्टः इत्युक्ते सन्तोषं प्राप्तवान् कश्चित् इत्युक्ते अल्पेनैव धनेन सः तुष्टः सन्तुष्टः च। तस्य धनेन किं प्रयोजनम्? यथा अवाप्तोपयुक्तार्थनिश्चिन्तस्य विपश्चितः अत्यल्पपरितुष्टस्य सन्तुष्टस्य धनेन किम्। अस्तु, अग्रिमं वयम् अग्रिमकक्षायां पठामः। इदानीं प्रश्नान् प्रष्टुं शक्नुवन्ति। भगिनी यत् पृष्टवती तत्र प्राचीनकाले संस्कृतेतरभाषाणां शब्दानाम् उपयोगः भवति स्म वा इति। तत्र वयं प्रसिद्धानि काव्यानि पश्यामः चेत् अथवा शास्त्रग्रन्थाः येषु शास्त्रेषु सर्वदापि तत्र विद्वद्गोष्ठी प्रचलति स्म, पंडितानां मध्ये चर्चा भवति स्म। तादृशेषु शास्त्रेषु ये ग्रन्थाः रचिताः अथवा प्रसिद्धकाव्यानि यानि रचितानि तत्र सर्वत्रापि कदाचित् एवं नियमः भवितुमर्हति। इत्युक्ते अपाणिनीयप्रयोगः तत्र कृतः चेत् तस्य स्वीकारः न भवति अथवा तस्य निराकरणं भवति इत्येतत् तत्र भवितुमर्हति। किन्तु अस्माकं संस्कृतवाङ्मये केवलम् एतादृशाः ग्रन्थाः एव न, एतादृशाः ग्रन्थाः केवलं 10%। ततोप्यधिकं 90% ग्रन्थाः कीदृशाः इत्युक्ते आयुर्वेदसम्बद्धाः सन्ति, गणितसम्बद्धाः सन्ति, सङ्गीतसम्बद्धाः, नृत्यसम्बद्धाः, पुनः ज्योतिषसम्बद्धाः, गणितसम्बद्धाः, वास्तुसम्बद्धाः, एवं असङ्ख्येषु विषयेषु संस्कृतग्रन्थाः सन्ति। तत्र सर्वत्रापि पाणिनीयव्याकरणस्य अथवा पाणिनीयव्याकरणनियमानां नियमेन अनुसरणं न कृतम्। बहुत्र कृतं, किन्तु अनेकेषु स्थानेषु न कृतम् इत्यपि दृश्यते। किमर्थम् इत्युक्ते ते यान् ग्रन्थान् रचयन्ति तेषु ग्रन्थेषु अपाणिनीयप्रयोगः अस्ति इति कारणेन तस्य तिरस्कारं केऽपि न कुर्वन्ति। किमर्थम् इत्युक्ते तत्र विषयः प्रधानः भवति। काव्येषु तथा न भवति। काव्यं किमपि सर्वैः अङ्गीकरणीयं चेत् तत्र विद्वद्गोष्ठ्यां तस्य तत् प्रस्तोतव्यं। तत्र तु अन्ये विद्वांसः सरलतया नाङ्गीकुर्वन्ति। तत्र यः कोऽपि दोषः भवति चेत् ते निराकुर्वन्ति इत्युक्ते ते अङ्गीकर्तुं सिद्धाः न भवन्ति। अतः तत्र सर्वत्रापि कविभिः जागरूकतया भवितव्यं। पुनः शास्त्रग्रन्थान् ये रचयन्ति तत्रापि शास्त्रग्रन्थाः इत्युक्ते पुनः व्याकरणशास्त्रस्य, अलङ्कारशास्त्रस्य, वेदान्तशास्त्रस्य, न्यायशास्त्रस्य इत्येवं तस्मिन् काले अतीव प्रचुरतया विद्वद्गोष्ठीषु येषु शास्त्रेषु चर्चा क्रियते स्म
तादृशशास्त्रग्रन्थेषु यदा भाषायाः प्रयोगं कुर्वन्ति तदानीं तु तत्र जागरूकाः भवन्ति स्म। अन्येषु विषयेषु तथा केऽपि व्याकरणम् अधिकं न पश्यन्ति। यतोहि इदानीं कश्चित् आयुर्वेदस्य ग्रन्थं रचयति इति चिन्तयन्तु, तत्र ये पठन्ति तेषां कृते विषयः प्रधानः भवति। सः व्याकरणदोषं करोति इति कारणेन तस्य ग्रन्थस्य निराकरणं कोऽपि कर्तुं न शक्नोति, यतोहि यः ग्रन्थं रचितवान् भवति सः तस्मिन् विषये अतीव तज्ञः भवति। इदानीं चरकः स्यात्, सुश्रुतः स्यात्, वाग्भटः स्यात्, तेषाम् आयुर्वेदग्रन्थेष्वपि अपाणिनीयप्रयोगाः सन्ति, किन्तु तेन कारणेन तस्य निराकरणं कोऽपि कर्तुं न शक्नोति, यतोहि ते तस्मिन् विषये तज्ञाः। सः विषयः सर्वेषामपि अपेक्षितः, अतः तैः अङ्गीकर्तव्यमेव इति कारणेन अपाणिनीयप्रयोगाः तत्र तत्र भवन्ति। धन्यवादः महोदय, उत्तमतया भवान् एक्स्प्लेन् कृतवान्, उत्तमं, धन्यवादः। मम मनसि एवमेव आसीत्, तस्मात् एव तदर्थमेव संस्कृतस्य पतनं जातम् इति। व्याकरणं यदि व्याकरणदृष्ट्या वयं सर्वं न रचयामः तादृशम् इति श्रुतं मया, तदर्थमेव पृष्टवती आसम्। तदेव तत्र बहुषु ग्रन्थेषु तत्र व्याकरणनियमानां पालनं तथा स्ट्रिक्ट्लि इत्युक्ते तथा आग्रहपूर्वकं नियमपूर्वकं न कृतम्। ನಮಸ್ಕಾರ, ನಾನು ಮಾತಾಡ್ಲಾ? ಖಂಡಿತ ಹೇಳಿ. ಅದಂದ್ರೆ ಗುರು ದಂಭೇನ ಸಿದ್ಧಸ್ಯ ಸಂಚಿತೇನ ಧನೇನ ಕಿಂ ಅಂದ್ರೆ, ಗುರು ದಂಭೇನ ಅಂದ್ರೆ ಅವನು ಮೋಸದಿಂದ ಅವನ ಸಂಗ್ರಹ ಮಾಡ್ತಾನೆ ಅಂತ ಆ ಅರ್ಥ ಬರುತ್ತಾ? ಸತ್ಯಂ. ಅದು ಆ ಧನ ಸರಿಯಲ್ಲ ಅಂತ ಹೇಳಿ ಆ ರೀತಿ. इत्युक्ते वञ्चनया सह धनं अर्जयति अथवा अन्यायमार्गेण धनम् अर्जयति, तेन धनेन किं प्रयोजनम् इति। ಆ ಧನ ಸರಿಯಲ್ಲ. ಆಮೇಲೆ ಟ್ಯಾಕ್ಸ್ ಇಂದ ಆ ಹಣ ಅಂದ್ರೆ ಆ ಕೃಷಿಕ 1/2 ಭಾಗವನ್ನು ರಾಜನೇ ಕೊಡ್ಬೇಕು, ಅದು ಟ್ಯಾಕ್ಸ್ ಅಂದ್ರೆ ಕರ ರೂಪದಲ್ಲಿ. ಆ ಕರ ರೂಪದಲ್ಲಿ ಹೇಗೂ ಅದು ದುಡ್ಡು ಅಂದ್ರೆ ಧನವೇ ತಾನೆ, ಆದ್ರೆ ಅದರಿಂದ ಏನು ಉಪಯೋಗ ಅಂದ್ರೆ ನಂಗೆ ಅದು ಅರ್ಥ ಆಗ್ಲಿಲ್ಲ. न तस्य तेन यत् धनं सम्पादितं तत् धनं नष्टं भवति इति। इत्युक्ते राजा तद् धनं कररूपेण स्वीकरोति। तत्र ममापि एवमेव सेम् क्लेशः आसीत्। तत्र तु धनं तु सम्यक् रीत्या एव अर्जितम् अस्ति किल। राज्ञः यदि महाराजः अधर्मं करोति चेत् एतस्य कः दोषः तत्र? तत्र शासकः एव सम्यक् नास्ति। तत् सत्यं, किन्तु कष्टं केन अनुभूयते अन्ते? एतेन खलु धनेन प्रयोजनं किम् इत्युक्ते येषः यद् धनं सम्पादितवान् तत् धनं सः उपभोक्तुं न शक्नोति इति। ಆ ಧನ ಅವನಿಗೆ ಸಿಗೋದಿಲ್ಲ, ಅದು ರಾಜನಿಗೆ ಹೋಗುತ್ತೆ ಆ ರೀತಿ ಆ ಹಣ. ಹಾಗೆ. ಆಮೇಲೆ ಕಲಮಾಕಾಂತ ವಿಶ್ವಸ್ಯ ವಶೀ ಕೃಷ್ಣಸ್ಯ ಭೋಗಿನ ಅಂದ್ರೆ ಅಂದ್ರೆ ಒಂದು ಪೆನ್ನಿಗೆ ಇಂಕ್ ಅಂದ್ರೆ ಶಾಯಿಯಿಂದ ಬರೆಯುವುದು, ಅದು ನಂಗೆ ಅದು ಅರ್ಥ ಆಗಿಲ್ಲ. ಅದು अत्र तु मशीकृष्णः इति शब्दः तत्र व्यङ्ग्यरूपेण उक्तः। ಅದು मशीकृष्णः इत्युक्ते तत्र मष्याः उपयोगं सः करोति खलु, तस्य उपयोगं करोति इति कारणेन सः कृष्णवर्णीयः सञ्जातः इति। सः तत्र कृष्णवर्णीयः इत्युक्ते स्वभावेन कृष्णः। स्वभावेन कृष्णः इत्युक्ते स्वभावेन असमीचीनः, स्वभावेन दुष्टः इत्यर्थः। ಹಾಗೆ ಆ ರೀತಿ तत्र मशीकृष्णः इत्युक्ते मष्याः उपयोगं सः करोति इति कारणेन सः कृष्णवर्णीयः सञ्जातः इत्युक्ते स्वभावेन सः दुष्टः सञ्जातः, तादृशस्य धनेन किं प्रयोजनम् इति। अतः मशीकृष्णः इति तत्र व्यङ्ग्यरूपेण।
ಅಂದ್ರೆ ಅದೇ ಅಂದ್ರೆ ಅದು ಇಂಕು ಮತ್ತು ಲೇಖನಕ್ಕಲ್ಲ ಸಂಬಂಧ. ಆ ಅದ್ರ ವರ್ಣ ಮಾತ್ರ, ಅದ್ರ ಬಣ್ಣ ಅಂದ್ರೆ ಕೃಷ್ಣ ತಾಮಸ ವರ್ಣ, ತಾಮಸ ಬಣ್ಣ ಗುಣ ಬರುತ್ತೆ ಅಂತ ಹೇಳಿ, ಗುಣದವನ ಅವನ ಹಣ ಉಪಯೋಗ ಅಲ್ಲ ಅಂತ ಹೇಳಿ. ಸರಿ ಸರಿ, ಸತ್ಯಂ ಸತ್ಯಂ. ಸರಿ, ನಮಸ್ಕಾರ, ಧನ್ಯವಾದ. अन्यः कोऽपि प्रश्नः अस्ति वा? महोदय, अत्र 55तमे श्लोके मुहुस्तृष्ण उपेक्षया इति अस्ति. तृण उपेक्षया, मुहुस्तृण उपेक्षया, मुहुस्तृण इति मुहुः इत्युक्ते मुहुः इत्यस्य पुनः इत्यर्थः. मुहुर्मुहुर् इति वदामः तदेव वा? सत्यं सत्यं, पुनः इत्यर्थः. महोदय, हास्यैकहेतुः हेतुना इति अस्ति, तत् सः तु बहुव्रीहिः खलु. हास्यैकहेतुना हेतुः इति पुल्लिङ्गशब्दः. अत्र तु तत्पुरुषसमासः एव स्वीकर्तुं शक्यते. हास्यस्य एकः हेतुः हास्यैकहेतुः इति. एकः हेतुः एकहेतुः, हास्यस्य एकहेतुः हास्यैकहेतुः इत्येवं. धनेन इति पदस्य विशेषणमस्ति हेतुना इति तृतीय. तत्र हास्यैकहेतुशब्दः तत्र नियतलिङ्गः इति कारणेन विशेषणं कदाचित् नियतलिङ्गमपि भवितुमर्हति. अवगतम्. नियतलिङ्गः हेतुशब्दः एव तत्र विशेषणम् इत्युक्ते उत्तरपदार्थः एव प्रधानः अत्र. इत्येव स्वीकर्तुं शक्नुमः. अनन्तरं कायस्थानं विषये क्षेमेन्द्रेण लिखितं काव्यं नर्ममाला वा? नर्ममाला इति तस्य काव्यमस्ति. कायस्थानं विषये कस्मिन् काव्ये तत्र उक्तम् इति इदानीम् अहं स्पष्टं न स्मरामि. नर्ममाला इति काव्यं तु अस्ति तस्य, किन्तु तत्रैव कायस्थानं विषये उक्तं वा इति न स्मरामि. अहं ज्ञात्वा वदामि, दृष्ट्वा वदामि. अनन्तरं दैवाधीनः इति अस्ति. दैवस्य अधीनं वा आधीनम्? अधीनम् अधीनम् इति. आम्. तर्हि मम अधीनम् आगतं कार्यं तत्र दैवे अधीनम् इति तत्र सप्तमी तत्पुरुषः एव वक्तुम् उचितः. दैवे अधीनं दैवाधीनम् इति. तर्हि मम अधीनम् आगतं कार्यम् इति वक्तुं शक्नुमः वा, अथवा मम अधीने आगतं? तत्र मम अधीनम् इति प्रायः न भवति, मयि अधीनम् इति वक्तव्यम्. यदि समासः क्रियते तर्हि मदधीनम् इति भवति. किन्तु यदि पृथक् पृथक् वक्तव्यं मयि अधीनम् इति वक्तव्यम्. अस्तु महोदय, धन्यवादः. अन्ये प्रश्नाः सन्ति वा? न सन्ति चेत् वयं समापयितुं शक्नुमः. अस्तु, शान्तिमन्त्रम् उक्त्वा समापयामि. सर्वे भवन्तु सुखिनः,
सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। शुभरात्रिः सर्वेभ्यः। महोदय भवान् एकनिमिषं तिष्ठति वा? ह्यूस्टन् कार्यविषये वक्तव्यमासीत्। भवतां प्राप्तुं बहु कष्टं भवति। तत्र इदानीं